ततः ज्योतिषा बाधते तमः निरुस्वसारमस्कृतोषसं दिव्यायते अपि दुहासते तमः सानो अध्यायस्याभयंनिते यमन्यविक्ष्णहि वृक्षे यवयस्तेन मुर्मे अथान सुतरा भव उपमापेपिषत्तमः कृष्णं व्याक्तमस्थित उषरिणेव यातय उपते गायिवाकरं वृणिष्व इति ऋग्वेदोक्तं रात्रिसूक्तं समाप्तम्। ॐ रात्रिं प्रपद्ये पुनर्भुं मयोभुं कन्यां शिखण्डिनीं पाशहस्तां युवतीं कुमारिणीमादित्यः श्रीचक्षुषे वान्तः प्रणय सुमो गन्धाय आपः स्नेहाय मनः अनुज्ञाय पृथिवै शरीरम्। इति सामविधानब्रह्मणोक्तं रात्रिसूक्तम्।